यस्मिन् सर्वं यतस्सर्वं यस्सर्वं सर्वदृक्तथा सर्वभावपदातीतं स्वात्मानन्दं स्मरामि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। कुत्रचित् आरम्भणीयम्, अतः अत्र आरभ्यते। विदितमेव एतत् यत् दर्शनेषु दर्शनीयतमं दर्शनं वेदान्तदर्शनमिति। वेदान्तदर्शनं प्रस्थानत्रये विभक्तमस्ति। तत्र श्रुतिप्रस्थानं, स्मृतिप्रस्थानं, न्यायप्रस्थानम् इति भेदः। श्रुतिप्रस्थानं तावत् उपनिषदः एव, वेदान्त इत्यपि कथ्यते। वेदानाम् अन्तिमभागः, वेदानाम् अन्तिमभागः उपनिषन्नाम्ना कथ्यते। गुरोः समीपे स्थित्वा ब्रह्मजिज्ञासा यत्र क्रियते, येन च ब्रह्मविद्या बोध्यते इति। एवं च श्रुतिप्रस्थानं, स्मृतिप्रस्थानम् इति। स्मृतिप्रस्थानं नाम भगवद्गीता एव। एवं न्यायप्रस्थानं बादरायण आचार्यैः रचित ब्रह्मसूत्राणि। तर्केण यत्र ब्रह्म साध्यते, युक्त्या च श्रुति उपोद्बलकतया यत्र अद्वयं ब्रह्म इति स्थाप्यते, तत्र सूत्राणि ब्रह्मसूत्राणि इति नाम्ना प्रसिद्धानि। अद्य वयं भगवद्गीतायाः स्मृतिप्रस्थानस्य विषये, तत्र आदौ स्मृतिप्रस्थानं, तस्य मूलं भगवद्गीता, तस्य मूलं, ततः परं तदुपरि विद्यमान शङ्कराचार्याणां भाष्यम् इत्येवं रीत्या पठित्वा गच्छामः। भगवद्गीता, भगवतः गीता, भगवद्गीता। भीष्मपर्वणि सः परमात्मा अर्जुनमुद्दिश्य भगवद्गीतां, ब्रह्मज्ञानं बोधितवान्। सा एव भगवद्गीता इति प्रसिद्धा। तत्र आचार्यैः भगवद्गीताविषये मोहमद्गुरेपि इदमुच्यते। भगवद्गीता किञ्चिदधीता, भगवद्गीता किञ्चिदधीता, गङ्गाजललवकणिका पीता, सकृदपि येन मुरारिसमर्चा, क्रियते तस्य यमेन चर्चा। यदि भगवद्गीता किञ्चिद्वा अध्ययनं कृतं, भगवद्गीतायाः अध्ययनं किञ्चिद्वा कृतं, भगवद्गीतायाः अध्ययनं येन वा क्रियते, एवञ्च गङ्गाजलं यः कणिकां पिबति, किञ्चिदेव गङ्गाजलं पिबति चेदपि पापादिकं नष्टं भवन्ति। एवं रीत्या भगवद्गीतायाः पठनं वा, पारायणं वा, पाठनं वा पुण्यप्रदं भवति, पुण्यप्रदं भवति। एवञ्च मोक्षसाधनभूत ज्ञानमप्युत्पादयति। अतः भगवद्गीतायाः अध्ययनं सर्वैः अवश्यं कर्तव्यमेव। सर्वत्र भगवद्गीतासु, उपनिषत्सु इत्येव उच्यते। उपनिषत् प्रतिपाद्य ब्रह्मैव अत्र विषयः। तत्र भग इति शब्दस्य निर्वचनकरणसमये विष्णुपुराणे इदम् उच्यते।
ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसश्रियः ज्ञानवैराग्ययोश्चैव षण्णां भग इतीरणः। समग्रस्य ऐश्वर्यस्य ईशितृत्वं यस्य अस्ति। अत्र ऐश्वर्यं नाम केवलं धनकनकादिकं न, जीविनाम् उपरि विद्यमान संपूर्ण नियन्त्रणम्। ईशितृत्वम् एवञ्च वीर्यस्य अनन्तशक्तिसामर्थ्यपराक्रमः यस्य, तादृशः भगवान्। एवमेव श्रियः, यशसः श्रियः, यशः शाश्वतकीर्तिः अथवा महिमा, श्रियः सकलसौन्दर्यसम्पदादिदिव्यतेजो युक्तः। एवञ्च ज्ञानवैराग्ययोश्चैव, ज्ञानं वैराग्यं भूतभविष्यद्वर्तमानादिविषयकं ज्ञानं। यदा साक्षात् ज्ञानं भवति तदानीं वैराग्यम् अवश्यं भवति। निर्लिप्तः आत्मकामः, आत्मरतिः, आत्मक्रीडः, आत्मन्येव यस्तुष्यति सः विरागी। श्ववान्ताशनवत् प्रपञ्चे वैराग्यं यस्य, एवं तादृश वैराग्यादिगुणवान् यः सः भग इति शब्दस्य वाच्यः भगवान्। एवं भगवतः गीता, भगवद्गीता श्रीकृष्णस्य परमात्मनः गीता। स्वयं सः भगवान् अर्जुनं निमित्तीकृत्य वदति, अर्जुनं निमित्तीकृत्य अस्माकं कृते वदति सः भगवान्। भगवद्गीता, भगवद्गीतायाः उपरि अनेके ग्रन्थाः रचिताः सन्ति विद्वद्भिः। तत्सर्वमपि भगवद्गीतायाः महिमाम् एव प्रतिपादयति। सर्वेषां कृते सुलभतया ब्रह्मज्ञानावगमनं कारयति, तथैव सुलभतया एव परमात्मनः स्वरूपमपि ज्ञापयति। एवं तदुपरि आचार्याणां भाष्यं यदस्ति, मुकुटस्योपरि मणिप्रायमिव दृश्यते। भामतिकाराः इदं वदन्ति, आचार्यकृतिनिवेशनमप्यवधूतवचोऽस्मदादीनाम्। आचार्याणां कृतिनिवेशनमेव अस्माकं वचसां सौन्दर्यं वर्धयति, एवञ्च अस्माकं वचः सम्यगपि भवति। यथा गङ्गाप्रवाहे रथ्योदकं यदि गत्वा मेलनं प्राप्नोति चेत् पुनः तत् रथ्योदकमिति न कथ्यते। गङ्गायाः पावित्र्यत्वं तस्यापि रथ्योदकस्य आगच्छति, तद्वत् आचार्याणां भाष्यमिति ते वदन्ति। एवं यत्र यत्र शङ्कराचार्याणां भाष्यमस्ति तत्र सर्वत्रापि मङ्गलश्लोक रचना अस्माभिः नैव द्रष्टुं शक्यते। तथापि अत्र भाष्यकाराः नारायणः परो व्यक्तात् इत्येवं रीत्या मङ्गलाचरणम् अदुः। मङ्गलाचरणं किमर्थं कर्तव्यम्? आर्षे त्रिविधं मङ्गलमस्ति।
मङ्गलाचरणं विघ्नध्वंसाय शिष्यशिक्षायै क्रियते। एवं नमस्कारात्मकं मङ्गलम्, आशीर्वादात्मकं मङ्गलं, वस्तुनिर्देशात्मकं मङ्गलम् इति मङ्गलं त्रिविधं भवति। मङ्गलस्य आचरणं मङ्गलाचरणं, येन ग्रन्थस्य, काव्यस्य, शास्त्रस्य, प्रवचनस्य वा निर्विघ्नसमाप्तिः, अध्येतुश्रेयः, दैवानुग्रहश्च सम्पद्यते। तादृशं शुभारम्भरूपं स्तवनं नमस्कारः आशीर्वादवस्तुनिर्देशात्मकरूपेण मङ्गलाचरणम् इति कथ्यते। आचार्य मम्मटः काव्यप्रकाशे मङ्गलाचरणस्य त्रिविधं निरूपयति। आशीर्नमस्क्रियावस्तुनिर्देशो वापि तन्मुखम् इति। आशीर्वादः, नमस्कारः अथवा वस्तुनिर्देशात्मकः मङ्गलाचरणं, येन शिष्याणां ग्रन्थस्य वा परिसमाप्तिः सम्यक् भवति। तत्र आदौ नमस्कारात्मकं मङ्गलं, यत्र ग्रन्थकर्ता स्वस्य इष्टदेवताम् अथवा गुरुं वा परब्रह्म वा नमस्करोति, तत् नमस्कारात्मकं मङ्गलम्। दैवानुग्रहप्राप्तिः, गुरुकृपालाभः, कार्यस्य निर्विघ्नपरिसमाप्तिरेव अस्य फलं। यथा तत्र कालिदासः रघुवंशकाव्ये वाघर्ताविव सम्पृक्तौ वाघर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति नमस्कारात्मकमङ्गलं रघुवंशे करोति। नाम नमः वन्दे, जगतः पितरौ वन्दे, पार्वती परमेश्वरौ वन्दे। अथवा नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। इदमपि नमस्कारात्मकं मङ्गलं। नमस्कृत्य, नारायणं नमस्कृत्य अस्य ग्रन्थस्य अध्ययनम् अहम् आरम्भं करोमि। इदं भवति नमस्कारात्मकं मङ्गलम्। एवञ्च आशीर्वादात्मकं मङ्गलं, यत्र ग्रन्थकर्ता अथवा ग्रन्थस्य पाठकः वा श्रोतॄणां स्वस्य एवञ्च सर्वेषां श्रोतॄणां श्रेयोभिलाषया मङ्गलम् आशंसति, तत् आशीर्वादात्मकं मङ्गलम् इति कथ्यते। तत्र सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इति वा। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीषाः, गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु इति आशीर्वादात्मकमङ्गलस्यैव उदाहरणम्। एवं ग्रन्थकर्ता देवतानमस्कारं न करोति, आशीर्वादमपि न ददाति, किन्तु ग्रन्थे यत् प्रतिपाद्यते तस्यैव विषये निदर्शनं करोति। नाम स्वीयग्रन्थे विद्यमान विषयम् आधृत्यैव मङ्गलम् आशंसति। तदेव वस्तुनिर्देशात्मकं मङ्गलम् इति उच्यते। तत्र उदाहरणम् अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रयेभीष्टसिद्धये। साक्षात् अग्रे उच्यमान परब्रह्मणः विषये एव साक्षात् उक्त्वा स्वीयग्रन्थस्य आरम्भः भवति। एवं ग्रन्थरचनादौ मङ्गलाचरणस्य प्रयोजनं किम् इत्युक्ते ग्रन्थस्य निर्विघ्नसमाप्तिः, निर्विघ्नतया मया यत् क्रियमाणमस्ति तत् समाप्तिः भवेत्
एवञ्च दैवानुग्रहप्राप्तिः, गुरुप्रसादलाभः, अध्येतुः श्रेयस्सम्पादनम्, एवञ्च ग्रन्थे प्रतिपाद्यविषयस्य उपस्थापनम् अथवा सूचनम् इत्यादि। अत्रापि भगवद्गीतायाः आरम्भे आचार्यभगवत्पादैः मङ्गलाचरणं कृतमस्ति। नारायणः परो व्यक्तात् अण्डमव्यक्तसम्भवम् अण्डस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी।